ओम श्री गणेशाय नमः। श्री शुक्र देव स्तोत्र। नमस्ते भार्गवो श्रेष्ठो देवदानव पूजितो वृष्टिरोध प्रकृते च वृष्टिगर्ते नमो नमः। देवयानी पितस्तुभ्यं वेद वेदांग पारगः परेणः तपसा शुद्धं शंकरो लोक शंकरः। प्राप्तो विद्यां जीवनाख्यां तन्मे शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थौ शोभासा भासिताम्बरः। यस्योदये जगत्सर्वं मङ्गलार्थभवेदिः अस्तं यात हैरेष्टं स्यादस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवमान् प्रपीडितान् विद्याजीव इक्षुको नमस्ते भृगुनन्दन। याति गुरुवो तुभ्यं नमस्ते कविनन्दनम्। बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारुण्यरूपाय नमस्ते करुणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठे शृणुयावापि लभते वाञ्छितं फलम्। कामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो भवेद्राज्यं स्त्रीकामो स्त्रीमुत्तमम्। भृगुवारे प्रयत्नेन पठितव्यं समाहितैः। अन्यवारे तु होरायां पूजयेत् भृगुनन्दनम्। रोगातो मुच्यते रोगात् भयार्तो मुच्यते भयात्। यद्यत् प्राप्यते वास्तु ततः प्राप्नोति सर्वदा। प्रातः काले प्रगतव्या भृगुपूजा प्रयत्नतः सर्वपाप विनिर्मुक्तः प्राप्नुया इच्छित सन्निधिः। श्री शुक्र देव स्तोत्र। नमस्ते भार्गवो श्रेष्ठो देवदानव पूजितो वृष्टिरोध प्रकृते च वृष्टिगर्ते नमो नमः। देवयानी पितस्तुभ्यं वेद वेदांग पारगः परेणः तपसा शुद्धं शंकरो लोक शंकरः। प्राप्तो विद्यां जीवनाख्यां तन्मे शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थौ शोभासा भासिताम्बरः। यस्योदये जगत्सर्वं मङ्गलार्थभवेदिः अस्तं यात हैरेष्टं स्यादस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवमान् प्रपीडितान् विद्याजीव इक्षुको नमस्ते भृगुनन्दन। याति गुरुवो तुभ्यं नमस्ते कविनन्दनम्। बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारुण्यरूपाय नमस्ते करुणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठे शृणुयावापि लभते वाञ्छितं फलम्। कामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो भवेद्राज्यं स्त्रीकामो स्त्रीमुत्तमम्। भृगुवारे प्रयत्नेन पठितव्यं समाहितैः। अन्यवारे तु होरायां पूजयेत् भृगुनन्दनम्। रोगातो मुच्यते रोगात् भयार्तो मुच्यते भयात्। यद्यत् प्राप्यते वास्तु
ततः प्राप्नोति सर्वदा। प्रातः काले प्रगतव्या भृगुपूजा प्रयत्नतः सर्वपाप विनिर्मुक्तः प्राप्न्या इच्छित सन्निधिः। श्री शुक्रदेव स्तोत्र। नमस्ते भार्गवो श्रेष्ठो देवदानव पूजितो वृष्टिरोध प्रकृते च वृष्टिगर्ते नमो नमः। देवयानी पितस्तुभ्यं वेद वेदांग पारगः परेणः तपसा शुद्धं शंकरो लोक शंकरः। प्राप्तो विद्यां जीवनाख्यां तन्मे शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थौ शोभासा भासिताम्बरः। यस्योदये जगत् सर्वं मङ्गलार्थ भवेदिः। अस्तं यात हेरिष्टं स्यादस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवमान् प्रपीडितान् विद्याजीव इक्षुको नमस्ते भृगुनन्दनं। याति गुरुवो तुभ्यं नमस्ते कविनन्दनं। बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रददात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारुण्यरूपाय नमस्ते करुणात्मने। स्तौ राजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठे शृणुयावापि लभते वाञ्छितं फलम्। कामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो भवेद्राज्यं स्त्रीकामो स्त्रीमुत्तमम्। भृगुवारे प्रयत्नेन पठितव्यं समाहितैः। अन्यवारे तु होरायां पूजयेत् भृगुनन्दनम्। रोगातो मुच्यते रोगात् भयार्तो मुच्यते भयात्। यद्यत् प्राप्यते वास्तु ततः प्राप्नोति सर्वदा। प्रातः काले प्रगतव्या भृगुपूजा प्रयत्नतः सर्वपाप विनिर्मुक्तः प्राप्न्या इच्छित सन्निधिः। श्री शुक्रदेव स्तोत्र। नमस्ते भार्गवो श्रेष्ठो देवदानव पूजितो वृष्टिरोध प्रकृते च वृष्टिगर्ते नमो नमः। देवयानी पितस्तुभ्यं वेद वेदांग पारगः परेणः तपसा शुद्धं शंकरो लोक शंकरः। प्राप्तो विद्यां जीवनाख्यां तन्मे शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थौ शोभासा भासिताम्बरः। यस्योदये जगत् सर्वं मङ्गलार्थ भवेदिः। अस्तं यात हेरिष्टं स्यादस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवमान् प्रपीडितान् विद्याजीव इक्षुको नमस्ते भृगुनन्दनं। याति गुरुवो तुभ्यं नमस्ते कविनन्दनं। बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रददात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारुण्यरूपाय नमस्ते करुणात्मने। स्तौ राजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठे शृणुयावापि लभते वाञ्छितं फलम्। कामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो भवेद्राज्यं स्त्रीकामो स्त्रीमुत्तमम्। भृगुवारे प्रयत्नेन पठितव्यं समाहितैः। अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं। रोगातो मुच्यते रोगात्
भयार्तो मुच्यते भयात् यद्यत् प्राप्यते वास्तु ततः प्राप्नोति सर्वदा। प्रातः काले प्रगतव्या भृगुपूजा प्रयत्नतः सर्वपाप विनिर्मुक्तः प्राप्न्या इच्छित सन्निधिः। श्री शुक्र देव स्तोत्र। नमस्ते भार्गवो श्रेष्ठो देवदानौ पूजितो वृष्टिरोध प्रकृते च वृष्टिगर्ते नमो नमः। देवयानी पितस्तुभ्यं वेद वेदांग पारगः परेणः तपसा शुद्धं शंकरो लोक शंकरः। प्राप्तो विद्यां जीवनाख्यां तन्मे शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थौ शोभासा भासिताम्बरः। यस्योदये जगत्सर्वं मङ्गलार्थ भवेदिहि अस्तं यात हेरिष्टं स्यादस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवमान् प्रपीडितान् विद्याजीव इक्षुको नमस्ते भृगुनन्दन। याति गुरुवो तुभ्यं नमस्ते कविनन्दनम्। बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रदात् तस्मै नमो नमः। नमः शुक्राय काव्याय रघुपुत्राय धीमहि। नमः कारुण्यरूपाय नमस्ते करुणात्मने। स्तौ राजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठे शृणुयावापि लभते वाञ्छितं फलम्। कामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो भवेद्राज्यं स्त्रीकामो स्त्रीमुत्तमम्। भृगुवारे प्रयत्नेन पठितव्यं समाहितैः अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं। रोगातो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्राप्यते वास्तु ततः प्राप्नोति सर्वदा। प्रातः काले प्रगतव्या भृगुपूजा प्रयत्नतः सर्वपाप विनिर्मुक्तः प्राप्न्या इच्छित सन्निधिः। श्री शुक्र देव स्तोत्र। नमस्ते भार्गवो श्रेष्ठो देवदानौ पूजितो वृष्टिरोध प्रकृते च वृष्टिगर्ते नमो नमः। देवयानी पितस्तुभ्यं वेद वेदांग पारगः परेणः तपसा शुद्धं शंकरो लोक शंकरः। प्राप्तो विद्यां जीवनाख्यां तन्मे शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थौ शोभासा भासिताम्बरः। यस्योदये जगत्सर्वं मङ्गलार्थ भवेदिहि अस्तं यात हेरिष्टं स्यादस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवमान् प्रपीडितान् विद्याजीव इक्षुको नमस्ते भृगुनन्दन। याति गुरुवो तुभ्यं नमस्ते कविनन्दनम्। बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रदात् तस्मै नमो नमः। नमः शुक्राय काव्याय रघुपुत्राय धीमहि। नमः कारुण्यरूपाय नमस्ते करुणात्मने। स्तौ राजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठे शृणुयावापि लभते वाञ्छितं फलम्। कामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो भवेद्राज्यं स्त्रीकामो स्त्रीमुत्तमम्। भृगुवारे प्रयत्नेन पठितव्यं समाहितैः अन्यवारे तु होरायां
पूजयेत् भृगुनन्दनम् रोगातो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्राप्यते वास्तु ततः प्राप्नोति सर्वदा प्रातः काले प्रगतव्या भृगुपूजा प्रयत्नतः सर्वपाप विनिर्मुक्तः प्राप्नुया इच्छित सन्निधिः। ओम श्री गणेशाय नमः। श्री शुक्रदेव स्तोत्र। नमस्ते भार्गवो श्रेष्ठो देवदानव पूजितो वृष्टिरोध प्रकृते च वृष्टिगर्ते नमो नमः। देवयानी पितस्तुभ्यं वेद वेदांग पारगः परेणः तपसा शुद्धं शंकरो लोक शंकरः प्राप्तो विद्यां जीवनाख्यां तन्मे शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थौ शोभासा भासिताम्बरः यस्योदये जगत् सर्वं मंगलार्थ भवेदिः अस्तं यात हेरिष्टं स्यादस्मै मंगलरूपिणे त्रिपुरावासिनो दैत्यान् शिवमान् प्रपीडितान् विद्याजीव इक्षुको नमस्ते भृगुनन्दन याति गुरुवो तुभ्यं नमस्ते कविनन्दनम्। बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणं वन्दितं जीवपुत्राय यो विद्यां प्रददात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारुण्यरूपाय नमस्ते करुणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः यः पठे शृणुयावापि लभते वाञ्छितं फलम्। कामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो भवेद्राज्यं स्त्रीकामो स्त्रीमुत्तमम्। भृगुवारे प्रयत्नेन पठितव्यं समाहितैः अन्यवारे तु होरायां पूजयेत् भृगुनन्दनम् रोगातो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्राप्यते वास्तु ततः प्राप्नोति सर्वदा। प्रातः काले प्रगतव्या भृगुपूजा प्रयत्नतः सर्वपाप विनिर्मुक्तः प्राप्नुया इच्छित सन्निधिः। श्री शुक्रदेव स्तोत्र। नमस्ते भार्गवो श्रेष्ठो देवदानव पूजितो वृष्टिरोध प्रकृते च वृष्टिगर्ते नमो नमः। देवयानी पितस्तुभ्यं वेद वेदांग पारगः परेणः तपसा शुद्धं शंकरो लोक शंकरः प्राप्तो विद्यां जीवनाख्यां तन्मे शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थौ शोभासा भासिताम्बरः यस्योदये जगत् सर्वं मंगलार्थ भवेदिः अस्तं यात हेरिष्टं स्यादस्मै मंगलरूपिणे त्रिपुरावासिनो दैत्यान् शिवमान् प्रपीडितान् विद्याजीव इक्षुको नमस्ते भृगुनन्दन याति गुरुवो तुभ्यं नमस्ते कविनन्दनम्। बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणं वन्दितं जीवपुत्राय यो विद्यां प्रददात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारुण्यरूपाय नमस्ते करुणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः यः पठे शृणुयावापि लभते वाञ्छितं फलम्। कामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो भवेद्राज्यं
स्त्रीकामं स्त्रीमुत्तमम् भृगुवारे प्रयत्नेन पठितव्यं समाहितैः अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं रोगातो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्राप्यते वास्तु ततः प्राप्नोति सर्वदा प्रातः काले प्रगतव्या भृगुपूजा प्रयत्नतः सर्वपाप विनिर्मुक्तः प्राप्नुयात् इच्छित सन्निधिः।